उग्रनृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो नरसिंह प्रचोदयात्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। ॐ श्री ईश्वर उवाच। वृत्तोत्फुल्ल विशालाक्षं विपक्षक्षयदीक्षितम् निनादत्रस्त विश्वाण्डं विष्णुम् उग्रं नमाम्यहम्। सर्वैरवध्यतां प्राप्तं सबलौघं दिते स्तुतम्। नखाग्रै शकले चक्रे यस्तं वीरं नमाम्यहम्। पदावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपम् भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम्। ज्योतिं शर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंश्रं तं नृसिंहं नमाम्यहम्। यन्नामस्मरणात् भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहम्। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितम् भक्तानां नाशयेद्यस्तु मृत्युमृत्युं नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनम् त्यक्तदुःखोऽखिलान् कामान् अश्नन्तं तं नमाम्यहम्। दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयम् प्रसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्च वर्धते। श्रीमन्त्रराजपदस्तोत्रं समाप्तम्।